श्री महागणाधिपतये नमः श्री महासरस्वत्ये नमः श्री गुरुभ्यो नमः हरि ओम ओम देवी वाजम जनेन्द्र देवास्ताम विश्वरूपाः पशवो वदन्ति सानो मन्द्रेशमोर्जन्धानाधेनुर्मागस्मान् भ्रष्टुदैतु अयं मुहूर्तशुभमुहूर्तोऽस्तु इश्शिवो नाम रूपाभ्याम्य देवी सर्वमङ्गलातयोः संस्मरणात्मं सां सर्वतो जयमङ्गलम् शुक्लांबरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नमदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नौ सुदिनं तदेव दाराबलं चन्द्रबलं तदेव विद्याबलं देवृन्दे लक्ष्मीपदे देङ्घ्रीकुस्वरामे सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थदातिके शरण्येत्रम्बके देवि नारायण नमोऽस्तुते विघ्नेशविदमार्ताडचन्द्रेन्द्रोपेन्द्रवन्दितानमो गणपतेभ्यं ब्रह्माणं ब्रह्मणस्पते नीहारशैलराजेन्द्रजानन्दोद्भवकारणं विघ्नान्धकारमार्तान्नं विघ्नराजं नमाम्यहं श्रीमहागणाधिपतये नमः श्री उमामहेश्वराभ्या नमः श्री लक्ष्मीनारायणाभ्या नमः श्री वाणी हिरण्यगर्भाभ्या नमः श्री शचीपुरन्दराभ्या नमः श्री अरुंधति वशिष्ठाभ्या नमः श्री महापादपदेभ्यो नमः श्री गुरुचरणारविन्दाभ्या नमः सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो वेदविद्भ्यो नमो नमः आजम्य प्राणानायम्या स्तमृक्षाल्या नमः शंभवे तमयो भवेज स्वाहा नमः शंकराय महेशकराय स्वाहा नमः शिवाय च शिवतराय स्वाहा शाश्वता जनम शिवाज नम स्थानवय नम भवानीपते नम भूतिशा नम त्रिपुरांधका नम त्रिनीना नम श्रीकंठा नम कालांतका जनम शर्वाज नम उग्राज नम भवान नम भर्गाज नम भीमा नम जगदान्नाथा नम क्षया नम श्रीनिधे नम रुद्राज नम महेश्वराज नम ईश्वराज नम महादेवाज नम उत्तिष्ठन्दो भूतपिशाचा एते भूमिभारका एतेषां विरोधेना ब्रह्म कर्म समारभेत् प्राणायामे नियोगः ओं भू ओं भुवः ओं सुवः ओं महः ओं जनः ओं तपः ओं सत्यम ओम दत्सवरे एण्यम भर्गो देव श्रीमह धियो जौन प्रोदया अदु ओमापोर्ज्योतिर्सौमृत ब्रह्म भोर्भवस्वरो मनुकोणंदर यजमानस्य उवाता समस्त दुर्दक्षय द्वारा श्री परमेश्वर उद्दिश्य श्री परमेश्वर प्रीत्यर्थम शुभाभ्याम शुभे शोभने मुहूर्ते महाशंभोराज्ञा प्रवर्तमानस्याद्य ब्रह्मणः द्वितीय प्रार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखंडे मेरोः दक्षिण दिग्भागे श्रीशैल महाक्षेत्रे यागमंडपे श्री गंगा भ्रमरांबासमेत मल्लिकार्जुन स्वामीदेवता चंडीश्वर स्वामीदेवता सन्निधो अस्मिन् वर्तमानेन व्यवहारकदान्द्रमानेन स्वस्ति श्री शार्वरणाम संवत्सरे दक्षिणायने वरसरुतो भाद्रपदमासे कृष्णपक्षे एकादश्यां वाजरः वाजरस्तु भानुवासरे शुभनक्षत्रे शुभयोगे शुभकरणे मंगल विशेष अनुशिष्टायां शुभतिथौ यजमानस्य श्रीमान् श्रीमतः ముందుగా రుద్రహోమం చేసుకునేటువంటి దాతల యొక్క గోత్రనామాలు ఓం వత్సగోత్రోద్భవస్య మనీష్నామధేయస్య జ్యోతినామధేవత్యాః సత్యనారాయణనామధేయస్య గౌరవనామధేయస్య సహకుటుంబానాం పగిడిపాలగోత్రోద్భవస్య లక్ష్మీనరసమ్మనామధేవత్యాః కృష్ణారెడ్డినామధేయస్య సహకుటుంబానాం ముదునోల్లగోత్రోద్భవస్య అచ్చిరెడ్డినామధేయస్య శ్రీలక్ష్మీనామధేవత్యాః సహకుటుంబానాం ఇప్పుడు మృత్యుంజయహోమం యొక్క దాతల యొక్క గోత్రనామాలు గౌతమసగోత్రోద్భవస్య వెంకటరమణారావు నామధేయస్య సుధానామధేవత్యాః సహకుటుంబానాం శాండిల్యసగోత్రోద్భవస్య హరివెంకటసుబ్బాలక్ష్మీనామధేయస్య సహకుటుంబానాం వెలిజనోల్లగోత్రోద్భవస్య శివచైతన్యనామధేవత్యాః నర్మదానామధేయస్య సహకుటుంబానాం గౌతమగోత్రోద్భవస్య హరిరాంబాలసుబ్రహ్మణ్యనామధేయస్య అపర్ణనామధేవత్యాః నివాసనామధేయస్య వివాన్నామధేయస్య ఆధర్వనామధేయస్య సహకుటుంబానాం మార్కండేయగోత్రోద్భవస్య రామకృష్ణనామధేయస్య ఝాన్సీరాణినామధేవత్యాః లాస్యకార్తీకనామధేయస్య సహకుటుంబానాం లాస్యకార్తీకనామధేయస్య రమణమ్మనామధేవత్యాః సహకుటుంబానాం శుశాలగోత్రోద్భవస్య శివకుమార్నామధేయస్య సహకుటుంబానాం కౌశికసగోత్రోద్భవస్య మల్లికార్జునశర్మనామధేయస్య శుభశ్రీనామధేవత్యాః రత్నసత్యసునీతానామధేవత్యాః రమ్యమానస ఈశ్వరీనామధేవత్యాః సహకుటుంబానాం షటమర్శనగోత్రోద్భవస్య హరిప్రసాదరావునామధేయస్య లలితానామధేవత్యాః శ్రీనివాసులనామధేయస్య ప్రసన్నలక్ష్మీనామధేయస్య నిఖిలేష్తేజనామధేయస్య సహకుటుంబానాం కౌండిన్యసగోత్రోద్భవస్య రాధాకృష్ణమూర్తినామధేయస్య పార్వతీనామధేవత్యాః వెంకటలీలామోహనరావునామధేయస్య సౌజన్యనామధేవత్యాః వెంకటనాగేశ్వరమ్మనామధేయస్య సహకుటుంబానాం అస్మాకమనుకోనందరూ సహకుటుంబానాం సపుత్రేవోత్రకాణాం సబాంధవానాం సపరివారాణాం క్షేమస్థైర్యధైర్య విజయ భయ ఆయురారోగ్యైశ్వర్యావృత్యర్థం ధర్మార్థకామ్యమోక్ష చతుర్విధ పురుషార్థసిద్ధ్యర్థం మనోవాంఛాబలసిద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వదా దిగ్విదాబలసిద్ధ్యర్థం యజమానస్య సహకుటుంబానాం సంపూర్ణ ఆరోగ్యదాబలసిద్ధిద్వారా
कर्कटी कृमरोग निवारणार्थम अपमृत्यु कन्नदोष व्याधि पीड़ा निवारणार्थम महामृत्युंजय देवता संपूर्ण अनुग्रह प्रसाद सिद्ध्यर्थम क्षिप्रमेव यजमानस्य मनस्संकल्प सिद्ध्यर्थम ये ये ग्रहाः अरिष्टस्थानेषु स्थितः देभ्यः स्वप्रकाशमान अतिशय शुभ एकादश स्थान भावाप्यर्थम आदित्यात्मक श्री रुद्रदेवतानुग्रह प्रसाद सिद्ध्यर्थम श्री गंगा भ्रमरांबा समेत मल्लिकार्जुन स्वामी देवता संपूर्ण अनुग्रह कटाक्ष सिद्ध्यर्थम रुद्रहवन सहित महामृत्युंजय हवनाख्ये कर्मणि आदौ जिन्नीश्वराज्ञा जिन्नीश्वर पूजाञ्च करिष्ये आदौ निर्विघ्नेन प्रसमावाप्यर्थम श्री महागणाधिपति पूजाञ्च करिष्ये तदंग कलशाराधनं करिष्ये कलशंगंध पुष्पाक्षतैरभ्यर्च्य ईशान कलशस्याग्रे पूर्वे तत्प्रशस्ता घोरो दक्षिणेशुजोजादस्तु पश्चिमे उत्तरे वामदेवस्य मध्ये जपर्वश्वहादौ भागे पराशक्ति विश्वोद्भासिकारणे सद्रूपं कलशाकारञ्जद्रूपं कलशच्युतिः मध्यस्थ जलमानन्द्रूपं साक्षाश्वात्मकं तत्र स्थलमुत्कृष्टं भवदेर्धोत्तमोत्तमम् चिदानंद संसाक्षा शिवरोपमिदस्पृत ओम आपोवादिगुं सर्व विश्वाभूतान्याव प्राणावाव पशव आपो नमाव मृतमाव सम्राडापो विराडाव स्राडाव छंदागुष्यापो ज्योतिगुष्यापो योगुष्याप सत्यमाव सर्वा देवता आपो भोर्भव स्वरापवोम गंगे जमुने जयविष्णे गोदावरी श्री नर्मदे सिंधुकावलेस्मिन् सन्निधिं कुरु आयान्द गणपति पूजार्थं रुद्रक्षयकारकाः कलशोदकेन पूजा द्रव्याणि संप्रोक्ष्य देवं आत्मानं संप्रोक्ष्य ओम असुनीदे मृणरस्माजुक्ष प्रणप्राणमेहनो देहि भोगं जोक्पश्यम सूर्यमच्चरन्दमनमदेमणयान स्वस्ति अमृतं वै प्राणामृतमाव प्राणानेव यथास्थानमुपैदे स्वामिन्न सर्वजगन्नाथ यावत् पूजावसानकं दात्मृद्भावेण बिम्बेऽस्मिन् सन्निधिं कुरु स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव अवकुण्ठितो भव प्रसीद प्रसीदा स्थिरासनं कुरु ॐ गणानां त्वा गणपतिगो हवामहे कविङ्गवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आन शृण्वन्नोतिभिः सेदसाधनं श्रीमहागणाधिपतये नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि सुवर्णरत्नखचदहेम सिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्धादमनीं समर्पयामि स्नपयामि ओम आपोष्ठामयो भोस्तान ऊर्जे धातना महेरणा यक्तिसे यो वश्वतमोरसस्तस्य भाजे देहनः उषतीर्वमादरः तस्मारङ्गमापवयस्य अक्षया जन्मधा आपोजने धातनः शुद्धोदक स्नानं समर्पयामि स्नानानन्तरं शुद्धादमनीं समर्पयामि अभिवस्त्रा श्वसनान्यर्षाभिधेनो सुदुःखा पूयमानः अभिचन्द्राभर्तवेनो हरण्याभिष्मानो देवसोम वस्त्रार्धोक्षतान् समर्पयामि यज्ञोपवेदं परमं पवित्रं प्रजापतेर्यत्सहजं वरस्ता आदु आयुष्यमग्रियं मृदमुं शुभ्रं यज्ञोपवेदं बलमस्तु तेजः उपवेदार्धोक्षतान् समर्पयामि गन्धद्वारान्दुराधरजा नित्यपुष्टाङ्गरीशिनीम् ईश्वरीगुं सर्वभूतानान्दाय महोपह्वये श्रियं श्रीगन्धान् धारयामि आजने देवराजने दूर्वारोहन्त पुष्पिणीः हृदाश्च पुण्डरीकान् समुद्रस्य गृहाय मे अलङ्करणार्थम् आभरणार्थ हरिद्रां कुङ्कुमविलेपनान् समर्पयामि अक्षतैः पुष्पैः पूजयामि ॐ सुमुखाय नमः ॐ एकदन्ताय नमः ॐ कपिलाय नमः ॐ गजकर्णिकाय नमः ॐ लम्बोदराय नमः ॐ विकटाय नमः ॐ विघ्नराजाय नमः ॐ गणाधिपाय नमः ॐ धूमकेतवे नमः ॐ गणाध्यक्षाय नमः ॐ फालचन्द्राय नमः ॐ गजाननाय नमः ॐ वक्रतुण्डाय नमः ॐ शूर्पकर्णाय नमः ॐ हेरम्बाय नमः ॐ स्कन्दपूर्वजाय नमः ॐ सर्वसिद्धिप्रदायकाय नमः श्रीमहागणाधिपतये नमो नमः नानाविधपरिमलपत्रपुष्पाक्षतानि समर्पयामि धूपं वनस्पतिर्भवेद्दिव्ये नानागन्धेषु संविधः आग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाग्रापयामि साक्षात् प्रत्यक्षदीपं दर्शयामि धूपदीपानन्दनं शुद्ध आचमनीयं समर्पयामि नैवेद्योऽम्बोर्भवस्वः सर्वरेण्यम्भर्गो देवसुधीमहि ध्योजन प्रचोदयातु सत्यं वर्तेन परिहिञ्जामि अमृतमस्तो अमृतोपास्तरणं श्री महागणाधिपतये नमः नारिकेलसहितकदलीभ्रान्वेदयामि ॐ प्राणाय स्वाहा अवमानाय स्वाहा अवम्यानाय स्वाहा अवमदानाय स्वाहा अवसुमानाय स्वाहा अवब्रह्मणे स्वाहा मध्ये मध्ये अमृतमाणि समर्पयामि अमृतापदानसूत्रापोजनं समर्पयामि हस्तोपवृक्षालयं वादोपवृक्षालयं मुखे शुद्धाजमणिं समर्पयामि ताम्बूलं समर्पयामि नीराजनम् ॐ हिरण्यपात्रं मधो पूर्णं ददाति मधव्यसानेति एकदा ब्रह्मणमपहरति एकधैवेजमानायस्तेजो दधाति कर्पूरानन्दनीराजनं दर्शयामि नीराजनानन्दं शुद्धाजमणिं समर्पयामि नमः पार्वतीपदये हर हर महादेव हर सुमुखश्चैकदन्तश्चकपिलो गजकर्णिकः लम्बोदरश्चकटोघराजोघनाधिपः धूमकेयोघनाधिकृपान्द्रो गजाननः वक्रदुन्न शूर्पकर्ण हैरम स्कंदपूर्वजः षोडशैदारनामाणि यःपडे सुनियादपि विद्यारम्भे वाहिज प्रवेशे नृघमे तथा संग्रामे सर्वकार्येषु विघ्नस्थ श्रीनादे नमो व्रातपदये नमो गणपतये नमः प्रमथपदये नमस्ते स्तुलम्बोदराय एकदन्ताय
विघ्न विनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः। तव पादारविन्दयोः वेदोक्त सुवर्ण दिव्य मंत्र पुष्पाञ्जलिं समर्पयामि, मनसा आत्मदक्ष नमस्कारान् समर्पयामि। यस्य स्मृत्याद नामोक्त्वा पूजा क्रियाशो न्यूनं सम्पूर्णाय सुज्योनिदमच्युतं, मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणाधिपायत् पूज्यं मया देवा परिपूर्णं तस्तेनया ध्यानामाहनादि। श्रीमहागणाधिपति षोडशोपचार पूजया भगवान् सर्वात्मकः, श्रीमहागणाधिपति सुप्रीदा सुप्रसन्ना वरदा भवन्तु। सर्वं श्रीपरमेश्वरार्पणमस्तु। महागणाधिपति प्रसादं यजमानस्य शिरसा गृह्णामि, सहस्रपरमादेवी शतमूलाशतां सर्वगो हरतु मे पापं दूर्वा दुःस्वप्ननाशिनि। महागणाधिपनुग्रह प्रसाद सिद्धिरस्तु। यज्ञेन यज्ञमेन देवास्तान धर्मान् प्रथमान्यासन्न, तेह नागं महिमानस्सन्देत्र पूर्वे साध्यास्सन्ति देवाः। गणपतिं यथास्थानं प्रवेशयामि पूजा काले पुनरागमनाय च। पूर्वोक्तेवंष्टायां शुभदधौ पूर्वसङ्कल्पप्रकारेण रुद्रहवनसहित महामृत्युंजय हवनाख्ये कर्मणि आदौ चिन्नीश्वराज्ञया चिन्नीश्वरपूजाञ्च करिष्ये। ओं तत्पुरुषाय विद्महे त्रिशूलधराय धीमहि तन्नश्चिन्नीश्वरप्रचोदया आदौ चिन्नीश्वराय नमः। ध्यायामि, आवाहयामि, आसनं समर्पयामि, पादयोः पाद्यं समर्पयामि, हस्तयोः अर्घ्यं समर्पयामि, मुखे शुद्धाजमनीं समर्पयामि, समर्पयामि। ओं मा भोष्ठामि योस्थान ऊर्जे धातनामहेरणाय जगत्से योवश्वतमोर्धस्तस्य भाजयदेहनः उषतीर्वमातरः तस्मानङ्गमामवयस्य अक्षया जन्मधा आपोजने धातनः। शुद्धोदक स्नानं समर्पयामि, स्नानानन्तरं शुद्धाजमनीं समर्पयामि, वस्त्रार्धोक्षतान् समर्पयामि, उपवेदार्थं पुष्पाक्षतान् समर्पयामि, श्रीगन्धान् धारयामि, अलङ्करणार्थम् आभरणार्थम् हरिद्रां कुङ्कुमविलेपनानि समर्पयामि, अक्षतैः पुष्पैः पूजयामि। ॐ चण्डाजनमः, ॐ प्रचण्डाजनमः, ॐ वीरचण्डाजनमः, ॐ रुद्रभद्राजनमः, ॐ प्रमथगणमुख्यसेविताजनमः, ॐ शिवपादसेवादुरन्धराजनमः, चिन्नीश्वरस्वामिदेवताभ्यो नमः। नानाविधपरिमलपत्रपुष्पाक्षतानि समर्पयामि, धूपमाग्रापयामि, धूरसुधुर्धुरुन्दुर्वदन्योऽस्मान्धुरसुतिन्धूर्वयं वयं धूर्वामः। धूपमाग्रापयामि, दीपं दर्शयामि, धूपदीपानन्तरं शुद्धाजमनीं समर्पयामि, नैवेद्योऽम्बोर्भवस्वः तत्सदर्वरेण्यं भर्गो देवस्रीमहि ध्योजनः प्रचोदयादु। चिन्नीश्वराय नमः, दध्यन्न निवेदयामि। ॐ प्राणाय स्वाहा, वानाय स्वाहा, व्यानाय स्वाहा, वमदानाय स्वाहा, वसमानाय स्वाहा, ब्रह्मणे स्वाहा। मध्ये मध्ये मृदमानं समर्पयामि, हस्तौ प्रक्षालयामि, पादौ प्रक्षालयामि, मुखे शुद्धाचमनीं समर्पयामि, ताम्बूलार्धे अक्षतानि समर्पयामि, नीराजनम्। ॐ घोरेभ्योऽघोरेभ्यो घोरघोरद्रेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते स्तुरुद्ररूपेभ्यः। कर्पूरानन्दनीराजनन्द्रश्यामनीराजनानन्दं शुद्धाजमनीं समर्पयामि, नमः पार्वतीपतये हर हर महादेव हर। ॐ तत्पुरुषाय विद्महे त्रिशूलधराय धीमहि तन्नश्चिन्नीश्वरप्रचोदयादु। ईशानस्रुविद्यानामीश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिव मे सदाशिवोम्। मन्त्रपुष्पाञ्जलिं समर्पयामि, मनसा आत्मवृक्षनमस्कारान् समर्पयामि, येन चिन्नीश्वरपूजेन भगवान् सर्वात्मकः। एतत्फलं श्रीचिन्नीश्वरस्वामिदेवता सुप्रीता सुप्रसन्ना वरदा भवन्तु। सर्वं श्रीपरमेश्वरार्पणमस्तु। यजमानस्य चिन्नीश्वरस्वामिदेवता सम्पूर्णनुग्रहकटाक्षसिद्धिरस्तु। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। पूर्वोक्तेवंष्ठायां शोधो श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं पूर्वसङ्कल्पप्रकारेण यजमानस्य सहकुटुम्बानां क्षेमस्थैर्यधैर्यविजयाभय आयुरारोग्येश्वर्यावृद्ध्यर्थम् अपमृत्युखण्डदोषव्याधिपीडानिवारणार्थं महामृत्युञ्जयवेदानुग्रहप्रसादसिद्ध्यर्थं यजमानस्य व्यापारे व्यवहारे दिनदिनाभिवृद्धिसिद्ध्यर्थं सर्वशत्रुनिवारणार्थं यजमानस्य क्षिप्रमेव मनस्सङ्कल्पसिद्ध्यर्थं सहकुटुम्बानां सम्पूर्ण आयुष्याभिवृद्ध्यर्थम् आदित्यात्मकश्रीरुद्रदेवतानुग्रहप्रसादसिद्ध्यद्वारा गङ्गापार्वतीभ्रमराम्बासमेत मल्लिकार्जुनस्वामिदेवतानुग्रहप्रसादसिद्ध्यर्थं यथाशक्तिरुद्रहवनसहित महामृत्युञ्जयहवनाख्यं कर्म करिष्ये। ॐ गणानां त्वा गणपतिगो हवामहे कविङ्गवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान् शृण्वन्नोदभिस्वाहा। మీరందరూ కూడా ఈ హోమం అయ్యేంత వరకు మనస్సులో ఓం నమ శివ అనే జపం చేసుకుంటూ ఉండండి. ఓం ఓం గణానాం త్వా గణపతిగో హవామహే కవింగవీనాం ఉపశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్నోదభిసేదాదన కృస్వాహా. ఓం గణానాం త్వా గణపతిగో హవామహే కవింగవీనాం ఉపశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆన శృణ్వన్నోదభిసేదాదన కృస్వాహా. ఓం గణానాం త్వా గణపతిగో హవామహే కవింగవీనాం ఉపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆన శృణ్వన్నోదభిసేదాదన కృస్వాహా. ఓం గణానాం త్వా గణపతిగో హవామహే కవింగవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదానష్టమన్నోదభిసేదాదన కృస్వాహా. ఓం గణానాం త్వా గణపతిగో హవామహే కవింగవీనాముపశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదానష్టమన్నోదభిసేదాదన కృస్వాహా.
ओं गणानान्त्वा गणपतिगो हवामहे कविङ्गवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानश्मन्नुद्भिस्सीधानग्स्वाहा ओं गणानान्त्वा गणपतिगो हवामहे कविङ्गवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा आनश्मन्नुद्भिस्सीधानग्स्वाहा ओं गणानान्त्वा गणपतिगो हवामहे कविङ्गवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा आनश्मन्नुद्भिस्सीधानग्स्वाहा ओं गणानान्त्वा गणपतिगो हवामहे कविङ्गवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा आनश्मन्नुद्भिस्सीधानग्स्वाहा महागणाधिपतय इदं नमः पूर्वोक्तेव गणधिष्ठायां शुभतिथौ रुद्रहवनाख्यं कर्म करिष्ये ओमस्य श्रीरुद्रस्य प्रश्नस्य अघोरतिः अनुष्टुप् छन्दः शङ्करजनमूर्तिशिरोभो योधावादित्यः परमुरुः श्रीरुद्रो देवता अग्निकर्मेष्टकायागो रुद्रहवनेन योगः शकलश्रीरुद्राध्यायश्च श्रीरुद्रो देवता एका गायत्री छन्दः तिस्रो नष्टभुः तिस्रः पङ्कजः सप्ताष्टभो द्वेजगत्यो परमेश्वरतिः श्रीगङ्गाभ्रमराम्बासमेत मल्लिकार्जुनस्वामिदेवता प्रीत्यर्थे यजमानस्य सङ्कल्पसिद्ध्यर्थे हवनेन योगः अग्निहोत्रात्मनेऽङ्गुष्ठाभ्यानमः दशपूर्णमासात्मने तर्जनीभ्यानमः चातुर्मासात्मने मध्यमाभ्यानमः निरूढवशम्दात्मने नामकाभ्यानमः ज्योतिष्ठोमात्मने कनिष्ठकाभ्यानमः सर्वयज्ञकर्तात्मने करतलकरपुष्ठाभ्यानमः अग्निहोत्रात्मने हृदयाधर्मः दशपूर्णमासात्मने धृधे स्वाहा चातुर्मासात्मने जिघाय वषडु निरूढवशम्दात्मने कवदायुम् ज्योतिष्ठोमात्मने नेत्रत्रयाय वषडु सर्वयज्ञकर्तात्मने हस्ताय हडु भूर्भवस्त्रोदिग्बन्धः ध्यानम् आपातालनभस्तान्नभुवन ब्रह्मा नमामि स्मरज्योतिष्पाटिकलिङ्गमौलिवलसत्पूर्णेन्द्रमान्दामृदैः अस्तोकाब्दलोकमेषमणशोरुद्रान्मा काञ्चपन्ध्यायदीप्सितसिद्धये ध्रुमदोक्प्रोपसिञ्जयच्छिवम् ब्रह्माण्डं याप्तदेहा भसदेह मरुजा भासमाना भुषङ्गैः कण्ठे कालाः कवर्ताः कलदशशकलाः छन्दकोदण्डहस्ताः दृक्षारुद्राक्षमाला सुललितभुषा शाम्भवामूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितभुवान परिच्छन्दुसौख्यं शम्भवे नमः स्वाहा ओं नमो भगवते रुद्राय नमः स्वाहा ओं नम नमस्ते रुद्रमन्यवदोदेशवे नमः नमस्ते सुधर्मणे बाहुभ्यावदे नमः स्वाहा यादेशिश्वदुमाशम्भूवदयदनुः शिवासुरव्यायातदयानोर्दमृ स्वाहा यादेर्दिशवादनोर्घोराबापकाशनीतयानस्तनुमासिन्दमयागृहन्तामिजागृहे स्वाहा यामिशुङ्गृहन्तस्तेभरिषस्तवे शिवाङ्गिर्तदां गुरुमाहिकुंसे पुरुषन्दकस्वाहा शिवेन्वदसा ताग्रसाच्छावदांसे धान सर्वमिज्जगदेक्षुमधुमरास स्वाहा अध्यवादि वक्ता प्रथमो दैव्य भषगो एकस्त सर्वान्जम्भयंसर्वाश्च धान्यस्वाहा असोव्यस्तामरो अरणदो भृस्वमङ्गलः ये जेमाको रुद्राभितो दक्षिषदातः सहस्रशोभै शाकुहेरैमहे स्वाहा असोव्यावसर्पदनीलग्रीवो विलोहितः उदयनं गोपादुषन्नदुषन्नदहार्यः उदयनं विश्वाभूतानस्वाप्रयादनस्वाहा नमोऽस्नीलग्रीवादःस्त्राक्षाय मीडुषे अथोयस्तत्वा नोहन्तेभ्यो करणमस्वाहा प्रमुञ्जधन्मर्थभयोराट्नियोर्जाम्यास्य देहस्तैषवः पराधाभगवो स्वाहा अवदत्सनत्मसृदे निषेधिल्यानामुखाजुवनस्मना भवस्वाहा विद्यन्धनकवर्जनभिल्योबाणवागुता अनेशन्नशेषवावृशनिशङ्गस्वाहा याते हेतुर्मेढस्ते बभूवते धनोहोदयास्मान् विश्वदस्तोमेष्मयावर्भजस्वाहा नमस्ते स्वायुधायानाय धृष्टमे उभाभ्यामदे नमो बाहुभ्यान्तमधन्मने स्वाहा परिते धन्मनो हेतरस्मान्मनक् विश्वतः अथोयशुदस्तवारयस्तन्ते हृक्स्वाहा नमो हिरण्यवाहमेधे नान्यध्यान्मदे नमस्वाहा नमो वृक्षेभ्यो हृगेशेभ्य पशूनामदे नमस्वाहा नमस्सस्मिञ्जनाध्येमदे धीनामदे नमस्वाहा नमो बुल्याय व्याधनेन्नामदे नमस्वाहा नमो हरिकेशायोपविदने पुष्टानामदे नमस्वाहा नमो भवस्य हेतेजगदामदे नमस्वाहा नमो रुद्रायादधामिने क्षेत्राणामदे नमस्वाहा नमो सुदायाहञ्जायवनामदे नमस्वाहा नमो रोहिदायस्पदे वृक्षाणामदे नमस्वाहा नमो मन्त्रेमाणजाय वृक्षाणामदे नमस्वाहा नमो भवन्तयवारुसायहृदीनामदे नमस्वाहा नमो उच्चैर्घोषाया कन्ने नेपत्येनामदे नमस्वाहा नमः कृष्णवेदाय धावदे सत्तनामदे नमस्वाहा नमः सहमानायनि व्याधना व्याधनीनामदे नमस्वाहा नमः कुकुभाणिशङ्गिनेश्चेनामदे नमस्वाहा नमोनि शङ्गणेश्वरमदे तस्करानामदे नमस्वाहा नमो वञ्जदे प्रवञ्जदयस्तायूनामदे नमस्वाहा नमोनि जलवे प्रजरायारण्यानामदे नमस्वाहा नमस्सृगाविद्भ्योजघागुंसद्भ्यामष्टनामदे नमस्वाहा नमो समद्भ्योणक्तञ्जरभ्यपकृन्दानामदे नमस्वाहा नमो उष्णीषिने गृजरागृञ्जानामदे नमस्वाहा नमयिषुमद्भ्योधन्वाभ्यत्यवो नमस्वाहा नमादन्वानेभ्यः प्रतिदधानेभ्यत्यवो नमस्वाहा नमायच्छद्भ्यो वृजद्भ्यत्यवो नमस्वाहा नमोऽसिद्भ्यो विद्युद्भ्यत्यवो नमस्वाहा नमासीनेभ्यश्चानेभ्यत्यवो नमस्वाहा नमस्तुभ्यो जाग्रभ्यत्यवो नमस्वाहा नमस्तिष्ठभ्यो दावद्भ्यत्यवो नमस्वाहा नमस्तभाभ्यः समापदिभ्यत्यवो नमस्वाहा नमो अश्वेभ्यो अश्वभ्यत्यवो नमस्वाहा नमाव्याधनीभ्यो विध्यन्तेभ्यश्च वा नमस्वाहा नमोगणाभ्यस्तृकुमहदेभ्यश्च वा नमस्वाहा नमो वृक्षेभ्यो वृक्षपतिभ्यश्च वा नमस्वाहा
नमो व्रातेभ्यो व्रातपतिभ्यश्च वर्णम स्वाहा नमो गणेभ्यो गणपतिभ्यश्च वर्णम स्वाहा नमो विरूपेभ्यो स्वरूपेभ्यश्च वर्णम स्वाहा नमो महद्भ्याक्षुल्लकेभ्यश्च वर्णम स्वाहा नमो ऋषिभ्यो रथेभ्यश्च वर्णम स्वाहा नमो रथेभ्यो रथपतिभ्यश्च वर्णम स्वाहा नमस्सेनाभ्यः सेनानिभ्यश्च वर्णम स्वाहा नमः क्षत्रुभ्यः संग्रहीतृभ्यश्च वर्णम स्वाहा नमस्तक्षभ्यः अर्धकारेभ्यश्च वर्णम स्वाहा नमः कुलालेभ्यः कर्मारेभ्यश्च वर्णम स्वाहा नमः कुञ्जिष्टेभ्यो निजादेभ्यश्च वर्णम स्वाहा नम ईशुगुरुभ्यो धन्मगर्भ्यश्च वर्णम स्वाहा नमो मृगयुभ्यः शनिभ्यश्च वर्णम स्वाहा नमः अश्वाभ्यः सुपतिभ्यश्च वर्णम स्वाहा नमो भवाज रुद्राज स्वाहा नमः शर्वाज पशुपतयेज स्वाहा नमो नीलग्रीवाज त्रिगण्डाज स्वाहा नमः कवर्दनेज व्युक्तकेशाज स्वाहा नमः सहस्राक्षाज जलधन्मनेज स्वाहा नमो गृहाज विष्टाज स्वाहा नमो मेढिस्तमय यशमतेज स्वाहा नमो प्रस्वाज वामनाज स्वाहा नमो बृहदेज वरिषेज स्वाहा नमो वृद्धाज समर्थनेज स्वाहा नमो क्रियाज प्रथमाज स्वाहा नमः आशवेज राज स्वाहा नम शीघ्रिया जुषीभ्याज स्वाहा नम ऊर्म्याजाव स्पन्याज स्वाहा नम स्रोतस्याज दीप्याज स्वाहा नमो ज्येष्ठाज कनिष्ठाज स्वाहा नम पूर्वजाजा व्रजाज स्वाहा नमो मध्यमाजापगल्भाज स्वाहा नमो धन्याज बुद्धियाज स्वाहा नम सौभ्याज पदहर्याज स्वाहा नमो याम्याज क्षेम्याज स्वाहा नम उर्वर्याज घल्याज स्वाहा नम श्लोक्याजावधान्याज स्वाहा नमो वन्याज कक्षाज स्वाहा नम श्रवाज पतिश्रवाज स्वाहा नम आजयनाजहृदाज स्वाहा नम शूराजाभिन्दतेज स्वाहा नम वर्मिनेज वरोधनेज स्वाहा नम बिल्विनेज वचनेज स्वाहा नम श्रुतायज श्रुतसेनाय स्वाहा नमो दुन्दुभ्याजाहनन्याज स्वाहा नमो धृष्टमेज प्रमुषाज स्वाहा नमो दूताज प्रहिताज स्वाहा नमो निशङ्गनेज शुतिमतेज स्वाहा नम स्थीर्ष्णेहमेजाधनेज स्वाहा नम स्वायुधाज धन्मनेज स्वाहा नम श्रुत्याज पथ्याज स्वाहा नम कात्याज नी ्याज स्वाहा नम सूद्याज रस्याज स्वाहा नमो नाद्याज वैषन्दाज स्वाहा नम कूप्याजावट्याज स्वाहा नमो वर्षाजावर्षाज स्वाहा नमो मेघ्याज उद्युत्याज स्वाहा नम ईद्याजाप्याज स्वाहा नमो वात्याज रेश्म्याज स्वाहा नमो वास्तव्याज वास्तुवाज स्वाहा नम सोमाज रुद्राज स्वाहा नम स्ताम्राजारुणाज स्वाहा नम शङ्गाज पशुपतयेज स्वाहा नमो उग्राज भीमाज स्वाहा नमो अग्रेवधाज दूरेवधाज स्वाहा नमो हन्द्रधनीयेज स्वाहा नमो वृक्षेभ्यो हरिकेशेभ्य स्वाहा नम स्ताराय स्वाहा नम शम्भमेदमयोभवेज स्वाहा नम शङ्कराजमयस्कराज स्वाहा नम शिवाय च शिवतराज स्वाहा नमस्तीर्थाद गुल्याज स्वाहा नमः पार्याजावार्याज स्वाहा नमः प्रतरणाय ज्योत्रणाय स्वाहा नमः आधार्यादालाद्याज स्वाहा नमः शिष्प्याज फेन्याज स्वाहा नमः सिगत्याय प्रवाह्याज स्वाहा नमः इरण्याज प्रवच्छाज स्वाहा नमः क्युमुझराज क्षीणाज स्वाहा नमः कवर्दनेज बलस्तेज स्वाहा नमो गोष्ठ्याज वृक्ष्याज स्वाहा नमः स्थल्प्याज गेह्याज स्वाहा नमः कार्त्याय परेष्ठाज स्वाहा नमो खदय्याज मेह्याज स्वाहा नमः पागुण सुद्याज रस्याज स्वाहा नमः शुष्क्याज अर्क्याज स्वाहा नमो लोप्याज औलप्याज स्वाहा नमः ऊर्व्याज सौम्याज स्वाहा नमः पन्यारमन्नहृद्याज स्वाहा नमः उपक्रमाणायजाभिकृतेज स्वाहा नमः आख्येतेज प्रक्षेतेज स्वाहा नमो वक्रगेभ्यो देवानां गुणदयेभ्य स्वाहा नमो वक्षीणगेभ्यो देवानां गुणदयेभ्य स्वाहा नमो वज्रन्नत्येभ्यो देवानां गुणदयेभ्य स्वाहा नमः अनिर्हतेभ्यो देवानां गुणदयेभ्य स्वाहा नमः अमीवत्येभ्यो देवानां गुणदयेभ्य स्वाहा त्रापयन्धस्पदे दृढनिर्लोहिता येषां मृषाणामेषां पशूनां माभैर्मा रोमो ईशाङ्कृतनाम स्वाहा यादेर्दुशिवातनो शिवाश्वाभेषि शिवार्द्रस्य भेषीयदेवानामृतिवधे स्वाहा इमागोरुताय दवसैकवर्धिने क्षेद्वीरा प्रभरामहे मतिं यथा न शमसद्वदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननादृग्स्वाहा दृढानोर्द्रोद्रमेश्कुसि क्षेद्वीरा नमधाविधेमदे यच्छन्दजो शमनना यजे पिता तदस्या मदवर्धप्रणीतौ स्वाहा मानो महान्तमतमानोर्भगं मानवक्षन्दमतमानमुक्षितं मानवधे पितरं मोदमातरं प्रियामाणः सर्वार्द्रैर्हस्ताहा मानस्तोकेतन यमानायुषमानो गोषमानोऽस्ति श्रीर्जः वीरान्मानोर्द्रभामितोऽवधीर्हविष्कन्दोऽनुमधाविधेमदे स्वाहा आराते गोघ्नवदपूर्वशघ्ने क्षैद्विराज नमस्मेदेस्तु रक्षादनधिजदेव ब्रोक्यथादनशरमैश्चतुपरः स्वाहा सुहि श्रुलङ्गत्र संयुमानं मृगन्नभेवहस्तमुग्रं मृणादित्रैर्द्रस्तवानो अन्यन्दैस्पन्नबन्धेन स्वाहा परिणोरुद्रस्य हेतुर्वणकुबलत्येषधर्मद्रघायोः अवस्त्रामघवद्भ्यश्चन श्रुमेभ्यस्तोकादिनयामणि स्वाहा मेढष्टमशपदमशुभाणुस्मना परमे वृक्षायुधन्निधाय कृत्तिमधानाचरमणा गम्यप्रदाकहि स्वाहा विकिरितविलोहि नमस्तेऽस्तु भगवः यास्ते सहस्रगुणे हेतयोऽन्यमुत्पन्नमुकुन्दा स्वाहा सहस्रान्नः सदा बाहुवास्तव हेतयः ताधामेशानो भगवः पराजीनामघाविस्वाहा सहस्रान्नः सुहोयोर्दाद्भूम्याम्
तेषात्रोजने धन्मास्ता अस्मन्न हत्यं नवेन्द्रक्षे भवाधि तेषात्रोजने धन्मास्ता नीलग्रीवाश्च विगंधा सर्वादः क्षमाचरा तेषात्रोजने धन्मास्ता नीलग्रीवाश्च विगंधा दिवकोर्द्रापश्युता तेषात्रोजने धन्मास्ता ये वृक्षे सत्पिंजरा नीलग्रीवा विलोहिता तेषात्रोजने धन्मास्ता ये भूतानामसुभिशेखासखवर्जिन तेषात्रोजने धन्मास्ता ये अन्येषु विद्यन्ते पात्रेषु बुधोजनानो तेषात्रोजने धन्मास्ता ये पथाबदरक्षय ऐलप्रदायुत तेषात्रोजने धन्मास्ता ये तीर्था प्रचलन सुखाबंदोनशंगिन तेषात्रोजने धन्मास्ता भूयागुंसचुषो रुद्राविदस्थिरे तेषात्रोजने धन्मास्ता अमोद्रेभ्यो ये सुयाम्येषामशवस्तेभ्यो दश प्रातिर्दश दक्षिणादश प्रतिजेर्दशोदी जेर्दशोर्धास्तेभ्यो नमस्ते नामेन्द्रेन्दुष्मोश्च नोद्देष्टितं भोजं भेदाम स्वाहा मोर्द्रेभ्यो येन्दरिक्षेयेषां वादेशपस्तेभ्यो दश प्रातिर्दश दक्षिणादश प्रतिजेर्दशोदी जेर्दशोर्धास्तेभ्यो नमस्ते नामेन्द्रेन्दुष्मोश्च नोद्देष्टितं भोजं भेदाम स्वाहा मोर्द्रेभ्यो ये दिव्येषां वृषमशवस्तेभ्यो दश प्रातिर्दश दक्षिणादश प्रतिजेर्दशोदी जेर्दशोर्धास्तेभ्यो नमस्ते नमेन्द्रेन्दुष्माश्चनोदेष्टं भजं भेदान् स्वाहा त्रयम्बकं पुष्टिवर्धनं उर्वारुकमिबन्धनान् वृत्योर्मुक्षेमामृतः स्वाहा यो रुद्रोऽग्नव्योऽप्स्योषधेषु यो रुद्राविश्वा भुवनाभिवेश तस्मै रुद्राय नमोऽस्तु स्वाहा एते सहस्रमयिदम्बाजामृत्योमर्त्याय हन्तवे तान् यज्ञस्य माजजा सर्वानमयामहे मृत्यवे स्वाहा मृत्यवे स्वाहा स्वाहा प्राणानां ग्रन्थिरसिरुद्रोमा विशान्तकः तेनान्नेनाप्याय स्वाहा अमोर्द्राय विष्टमे मृत्युर्मे बाहि स्वाहा सदाशिवो यजमानस्य सर्वापमृत्युर्नश्यत्यायुर्वर्धतां दीर्घमायुः आदित्यात्मने श्रीरुद्राय इदं नमः अग्निहोत्रात्मने हृदयाधर्मः दृशपूर्णमासात्मने दृढे स्वाहा जातुर्मासात्मने जुहाय वसुरु निरुढभुङ्गात्मने कपदा हिं ज्योतिष्ठमात्मने नेत्रत्रयाय वसुरु सर्वज्ञकर्तात्मने हस्त्राय खडु भूर्भुवस्तुरन्तिग्विमोकः ध्यानम् शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चवक्त्रनेत्रं शूलं वज्रं च खड्गं परशोभयं दक्षभागे वहन्तं आगं पाशं च घण्टां पलयोहतवहं शाङ्कुशं मामभागे नानालङ्कारयुक्तं स्फटिकमनिभं पार्वतीशं नमामि अनेन रुद्रहवनेन भगवान् सर्वात्मकः इति तन्त्रयज्ञेषु सुप्रीनाथो यज्ञेश्वरार्पणमस्तु यजमानस्य श्रीगङ्गाभ्रमराम्बासमेत मल्लिकार्जुनस्वामिदेवता सम्पूर्णानुग्रहप्रसादसिद्धिरस्तु पूर्वोक्तेवं निषेधिष्ठायां शुभदिशो पूर्वसङ्कल्पप्रकारेण अपमृत्युगण्डदोषव्याधिपीडानिवारणार्थम् आयुगण्डदुर्दोषनिवारणार्थं महामृत्युञ्जयदेवतानुग्रहप्रसादेन मृत्युञ्जयहवनाख्यं कर्म करिष्ये మీరందరూ కూడా వరుసగా ఒక్కొక్కరుగా లేచి వచ్చేసి ఆ నవధాన్యాలు మూడు సార్లుగా ఓం నమ శివాయ అనుకుంటూ అందులో వేసేసి మళ్ళీ కూర్చోండి ముందు మీరు వేయండి మీరు వేసిన తర్వాత వాళ్ళు వేస్తారు ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భోర్భువ వస్త్రేం గమ్యామహే సుగంధిం పుష్టివర్ధనం గురువారుగుందనాద్యోరక్షిమామృత స్వాహా ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భూర్భువస్సు వస్త్రేమ గమదామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకవిబంధనా నిత్యోర్ముక్షేమామృత స్వాహా ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భూర్భువస్సు వస్త్రేమ గమదామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకవిబంధనా నిత్యోర్ముక్షేమామృత స్వాహా ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భూర్భువస్సు వస్త్రేమ గమదామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకవిబంధనా నిత్యోర్ముక్షేమామృత స్వాహా ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భూర్భువస్సు వస్త్రేమ గమదామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకవిబంధనాత్యోర్ముక్షేమామృత స్వాహా ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భూర్భువస్సు వస్త్రేమ గమదామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకవిబంధనాత్యోర్ముక్షేమామృత స్వాహా ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భూర్భువస్సు వస్త్రేమ గమదామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకవిబంధనాత్యోర్ముక్షేమామృత స్వాహా ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ చేతులు తీసుకోండి ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భూర్భువస్సు వస్త్రేమ గమదామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకవిబంధనాత్యోర్ముక్షేమామృత స్వాహా ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భూర్భువస్సు వస్త్రేమ గమదామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకవిబంధనాత్యోర్ముక్షేమామృత స్వాహా ఓం భూ చేతులకు తీసుకోండి ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భూర్భువస్సు వస్త్రేమ గమదామహే సైడ్కి రండి కెమెరా కట్టడం రాకుండా సైడ్ నుంచి చూడండి ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భూర్భువస్సు వస్త్రేమ గమదామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకవిబంధనాత్యోర్ముక్షేమామృత స్వాహా ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భూర్భువస్సు వస్త్రేమ గమదామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకవిబంధనాత్యోర్ముక్షేమామృత స్వాహా ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భూర్భువస్సు వస్త్రేమ గమదామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకవిబంధనాత్యోర్ముక్షేమామృత స్వాహా ఓం భూ ఓం భువ
ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगंधिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनान् मृत्योर्मुक्षीमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवर्धनात्योरक्षमामृतः स्वाहा ओम भोः ओम भवः ओम स्वाह ओम हौम ओम जुम ओम सह
ओम भोर्भुवस्सु वस्त्रेमं यजामहे सुगन्धिं पुष्टिवर्धनं यजमानस्या मृत्योर्मा बालय बालया रोगान् मोचय मोचय आयुर्वर्धय वर्धय अपमृत्युभयन्नाशय नाशया दीर्घायुष्पन्दं कुरु कुरु उर्वारुकबन्धनान् मृत्योर्मुक्षेमामृता आदौ सहजोम् ओं स्वाहा भुवः भूः ओं स्वाहा ओं भूः ओं भुवः ओं स्वाहा ओं हौं ओं जुं ओं सः ओं भोर्भुवस्सु वस्त्रेमं यजामहे सुगन्धिं पुष्टिवर्धनं यजमानस्या मृत्योर्मा बालय बालया रोगान् मोचय मोचय आयुर्वर्धय वर्धया अपमृत्युभयन्नाशय नाशया दीर्घ आयुष्मन्दं कुरु कुरु उर्वारुकबन्धनान् मृत्योर्मुक्षेमामृता आदौ सहजूं ओं स्वाहा भुवः भूः ओं स्वाहा ओं भूः ओं भुवः ओं स्वाहा ओं हौं ओं जुं ओं सः ओं भोर्भुवस्सु वस्त्रेमं यजामहे सुगन्धिं पुष्टिवर्धनं यजमानस्या मृत्योर्मा बालय बालया रोगान् मोचय मोचय आयुर्वर्धय वर्धया अपमृत्युभयन्नाशय नाशया दीर्घ आयुष्मन्दं कुरु कुरु उर्वारुकबन्धनान् मृत्योर्मुक्षेमामृता आदौ सहजूं ओं स्वाहा भुवः भूः ओं स्वाहा महामृत्युञ्जयाय इदन्नमः अनेन महामृत्युञ्जय हवनेन भगवान् सर्वात्मकः यत् फलं श्रीज्ञेश्वरसुप्रीणा यज्ञेश्वरार्पणमस्तु महामृत्युञ्जय देवता सुप्रीता सुप्रसन्ना वरदा भवन्तु यजमानस्य महामृत्युञ्जय देवता सम्पूर्णनुग्रहप्रसादेन यजमानस्य शरीर आरोग्यता बलसिद्धिरस्तु हों प्रतिष्ठा मृत्ति का महादयाद्रह्म विसर्जना ओम जित्तंजस्वाहा स्वाहाजस्वाहाजस्वाहाजस्वाहाजस्वाहा विज्ञानायन्मा विज्ञानञ्जस्वाहा विज्ञानायन्मा मनश्चस्वाहा मनसैतन्मा शक्रुरेश्चस्वाहा शक्रुयान्मा बृहच्चस्वाहा बृहैतन्मा पूर्णमाश्चस्वाहा पूर्णमासैन्मा दर्शश्चस्वाहा दर्शायन्मा रथन्द्रञ्जस्वाहा रथन्द्रायन्मा प्रजापदर्जयान्द्राय विष्णे प्राच्यदग्रहणाजेशतस्मैभस्मनन्द सर्वासर्गसहिहव्योभवस्वाहा प्रजापदैतन्मा अग्निर्भूतानामसुरस्मात्तस्मिन् ब्रह्मणस्मिन्त्रेयस्यामाशिहस्यामृधायामकर्मणस्य देवोत्यगस्वाहाग्नेयभूतानामवेदन्नोमायन्द्रो ज्येष्ठानामसुरस्मात्तस्मिन् ब्रह्मणस्मिन्त्रेयस्यामाशिहस्यामृधायामकर्मणस्य देवोत्यगस्वाहा इन्द्र ज्येष्ठानामसुरेदन्नोमा यमः पृथिव्यादृतस्मात्तस्मिन् ब्रह्मणस्मिन्त्रेयस्यामाशिहस्यामृधायामकर्मणस्य देवोत्यगस्वाहा यमाय पृथिव्यानामसुरेदन्नोमा वायुरन्तरिक्षस्यादृतस्मात्तस्मिन् पुरधायामकर्मणस्य नेवहोत्यगस्वाहा वायवेन्द्रक्षस्याधृतेतन्नोमा सूर्यो दिवोधिवतस्मात्तस्मिन् ब्रह्मणस्मिन्त्रेयस्यामाशिहस्याम् पुरधायामकर्मणस्य नेवहोत्यगस्वाहा सूर्याय दिवोधिवतेतन्नोमा चन्द्रमानक्षत्राणामधिवतस्मात्तस्मिन् ब्रह्मणस्मिन्त्रेयस्यामाशिहस्याम् पुरधायामकर्मणस्य नेवहोत्यगस्वाहा चन्द्रमसेनक्षत्राणामधिवतेतन्नोमा बृहस्पतिर्ब्रह्मणोधिवतस्मात्तस्मिन् ब्रह्मणस्मिन्त्रेयस्यामाशिहस्याम् पुरधायामकर्मणस्य नेवहोत्यगस्वाहा बृहस्पतये ब्रह्मणोऽधिदेतन्मा मित्रस्थित्यानामसुभितस्मात्तस्मिन् ब्रह्मणस्मिन्त्रेयस्यामाशिष्यामृधायामकर्मणस्यान् देवोत्यगस्वाहा मित्राय सत्यानामसुभितेतन्मा वरुणोपामसुभितस्मात्तस्मिन् ब्रह्मणस्मिन्त्रेयस्यामाशिष्यामृधायामकर्मणस्यान् देवोत्यगस्वाहा वरुणायापामधिपतैतन्मा समुद्रस्रोत्यानामसुभितस्मात्तस्मिन् ब्रह्मणस्मिन्त्रेयस्यामाशिष्यामृधायामकर्मणस्यान् देवोत्यगस्वाहा समुद्राय श्रोत्यानामधिवतेतन्नोमा नगुसाम्राज्यानामधिवतन्मात्तस्मिन् ब्रह्मणस्मिन्त्रेयस्यामाशिष्यामृधायामकर्मणस्यान् देवोत्यगस्वाहा अन्नाय साम्राज्यानामधिवतैतन्नोमा सोमवोषधीनामधिवतस्मात्तस्मिन् ब्रह्मणस्मिन्त्रेयस्यामाशिष्यामृधायामकर्मणस्यान् देवोत्यगस्वाहा सोमायोषधीनामधिवतैतन्नोमा सविता प्रसवानामधिवतस्मात्तस्मिन् ब्रह्मणस्मिन्त्रेयस्यामाशिष्यामृधायामकर्मणस्यान् देवोत्यगस्वाहा सवित्रय प्रसवानामधिवतैतन्नोमा रुद्रः पशूनामधिवतस्मात्तस्मिन् ब्रह्मणस्मिन्त्रेयस्य माशिष्यस्यामृधायामकर्मणस्यान् देवोत्यगस्वाहा रुद्राय पशूनामधिवतैतन्नोमा द्वष्टारूपाणामधिवतस्मात्तस्मिन् ब्रह्मणस्मिन्त्रेयस्यामाशिष्यस्यामृधायामकर्मणस्यान् देवोत्यगस्वाहा त्वष्टेरूपाणामधिवतैतन्नोमा विष्णुः पर्वतानामधिवतस्मात्तस्मिन् ब्रह्मणस्मिन्त्रेयस्यामाशिष्यस्यामृधायामकर्मणस्यान् देवोत्यगस्वाहा विष्णवे पर्वतानामधिवतैतन्नोमा मरुतो गणानामधिपतयस्ते मामन्तस्मिन् ब्रह्मणस्मिन्त्रेयस्य माशिष्यस्यामृधायामकर्मणस्य नेवोत्यगस्वाहा मरुभ्यः गणानामधिभ्येदन्नोमार्दाशावृतामग्निर्गन्धर्वस्योहृदयोत्र ऊर्जोनामिदं नोक्तमावदा इदं ब्रह्मक्षमानस्मै स्वाहा अर्दादाहेर्दाम्नेर्मदां स्वाहा वसुदेभ्योतुर्भ्यो उर्भेदन्नोमासुहृदवत्सुदा सूर्योगन्धर्वस्य शमरीतयोत्रस आयुभो नामसिदं ब्रह्मक्षमावदा इदं ब्रह्मक्षत्रमानस्मै स्वाहा सगुहिदास्वाम्ने सूर्यागन्धर्वणदां स्वाहा मरीचिभ्यभ्यभ्याभेदं नुमा सुषुम्न सूर्यरश्मै चतुर्मा गन्धर्वस्य शनक्षत्राण्यतरसो वेगुरयो नाम स इदं ब्रह्मक्षत्रमा तदा इदं ब्रह्मक्षत्रमानस्मै स्वाहा सुषुम्नाय सूर्यरश्मे चतुर्मुषे गन्धर्वाणमदां स्वाहा नक्षत्रेभ्योत्रुभ्य वेगुर्भेदं नुमा भुज्युसुपर्णो यज्ञोगन्धर्वस्य शदक्षिणा प्रशस्तमानामसैदं ब्रह्मक्षत्रमा तदा इदं ब्रह्मक्षत्रमानस्मै स्वाहा भुज्यवै सुवर्ण यज्ञागन्धर्वान्मदाभ्यस्वाहा दक्षिणाभ्यप्रभ्यत्वाभेदं नुमा प्रजापतिर्विश्वकर्मामनोगन्धर्वस्य रक्षामान्यप्तर सौवर्ण योनामसैदं ब्रह्मक्षत्रमावदा
इदं ब्रह्म कृतमान्नस्मै स्वाहा प्रजापतये विश्वगणे मृषेकन्दमदाभ्य स्वाहा रक्षामेभ्यो तुर्भ्यो वन्यभेदं नमः ईशिरो विश्वविजापातो गन्धर्वस्य स्यापोऽप्सरसो मदानामसै इदं ब्रह्म कृतमादा इदं ब्रह्म कृतमान्नस्मै स्वाहा ईशिराय विश्वसे वादाय गन्धर्वार्मदाभ्य स्वाहाभ्यो तुर्भ्यो मदाभेदं नमः भुवनस्य पदेयस्य त उपरिग्रहयदा गुरु ब्रह्मणस्मे क्षत्राय महेशनो राष्ट्राचार्य राजपोषको सुवीर्यको संवत् श्रीनाग स्वस्ति स्वाहा भुवनस्य पादाय इदं नमः परमेश चतुर्मुक्तिर्गन्धर्वस्य विश्वमप्सरसो भुवो नाम सहित ब्रह्म कृतमावदाय ब्रह्म कृतमान्नस्मै स्वाहा परमेश्वरे अधिपतये मृत्युवे गन्धर्वान् मदाभ्य स्वाहा विश्वस्मात्सरभो भूभेदं नमः शुक्षित शुभद्रभगतप्रवान् वर्जुन्यो गन्धर्वस्य विद्युतोऽप्सरसौरुजो नाम सहित ब्रह्म कृतमावदा इदं ब्रह्म कृतमान्नस्मै स्वाहा सुक्षितये सुभूतये भद्रकदे सुहृदे पर्जन्याय गन्धर्वान्मदाभ्य स्वाहा विद्युभ्योतुरभ्योर्भेदं नमः दूरे हेदयोक्तिर्गन्धर्वस्य प्रजाप्सरसो भीर्वो नाम सहित ब्रह्म कृतमावदा इदं ब्रह्म कृतमान्नस्मै स्वाहा दूरे हेदयमुच्युवे गन्धर्वान्मदाभ्य स्वाहा प्रजाभ्योतुरभ्यो भीरुभेदं नमः जारकमण काशीकामो गन्धर्वस्य स्याधयोऽप्सरसो चोदयं दीर्नाम सहित ब्रह्म कृतमावदा इदं ब्रह्म कृतमान्नस्मै स्वाहा चारवय कृपणकाशने कामाय गन्धर्वान्मदाभ्य स्वाहा आदिभ्योतिर्भ्योजिन्दे भेदं नमः सनो भुवनस्य पदयस्य त उपरिग्रहयदा उरुब्रह्मणेऽस्मे क्षत्राय महिशर्मयच्च स्वाहा भुवनस्य पदये ब्रह्मण इदं नमः प्रजापतिमनसा ध्याजन् यदस्य कर्मणोतिरिर्जुद्वान्यो निमहाकरो अग्निश्च स्वष्टुद्वद्वान् सर्वभ्रष्टुभुजं करोति स्वाहा अग्ने स्विष्टुकृते इदं नमः क्षम्याबोह्य मध्यमवर्धिं विसृजेतु युगपतिद्रो विसृजेदाघारविन्दौ प्रभृत्यादनुभेदं नमः परिधीनभ्रमन्द्रिया सर्गस्रावेणाभिजुहोदे वसुभ्योर्द्रेभ्यादित्येभ्यः सर्गस्रावभागेभ्येदं नमः अस्मिन्कृते होमकर्मणि अनाज्ञात् प्राच्तमनं ऋष्येवोमनाज्ञातमिदाज्ञातं यज्ञश्चेदमिधो आज्ञेन्द्रस्य कल्प यत्तमोहिवेत् यथाधृग्स्वाहाज्ञेतं नमः पुरुषमिदो यज्ञो यज्ञपुरुषमिदः अग्निस्य कल्प यत्तमोहिवेत् यथाधृग्स्वाहाज्ञेतं नमः यत्ता कर्त्रामणथा देन्द्रक्षान् यज्ञस्मयमतादः अग्निष्टद्धोदा कर्तव्यद्विजानन्दिष्टो देवांशादिस्वाहाज्ञेतं नमादुन्नो ज्ञेमस्य विद्वान् देवस्य हेडो व्याधिष्ठाः यजिष्ठो वह्न्यतमसोदुषा नो विश्वाद्वेषाकुं सुप्रमुख्यस्य स्वाहा अग्निवणाभ्यादं नम आभिर्गीर्भिर्यदो नमो नमाप्याह्य वर्धमानः यदा स्वदुर्व्योमहिवोत्तराजभूष्टवादोदेश्याम स्वाहा इंद्राय हरिवदैतं नोमायदं विश्वरुक्मय त्रेधान्यदधे पदं समूढमस्य बागुं धरे स्वाहा विष्णुमेदं नोमाद्रह्मकुमुदामहे गन्धिं मुक्तिवर्धनं रुवार्गवन्दनार्थ्योरुक्षिमामृत स्वाहा ब्रह्मकायदं नोमायद्विद्वागुं सहृद्वागुं समुग्धा कुर्वन् ऋयद्विजः अग्निर्मादस्मादेन ध श्रद्धा देवी च स्वाहा अग्ने श्रद्धादेव्यादं नोमास्कान्योद्वीमस्कार भोय वागाः स्कन्नेमा शाभुना स्कन्नो यज्ञप्रजनयितो स्कान्नप्राजन्ना स्कन्नाद्य देवशाः स्कन्नात्मेभ्य स्वाहा स्कन्नाद्भ्यो देवताभ्येदं नमः यन्म आत्नो मिन्दाभूदग्निपुनराः जातवेदावचर्जन स्वाहा मिन्दाभ्यो देवताभेदं नमः पुनरग्निश्चक्रुदात्मनरेन्द्रोपहस्पतिः पुनर्मेश्वराञ्जुगृहत्मक्षो स्वाहा अग्नेन्द्रपुरःस्पत्येष्वभ्येदं नमः पुनस्ताद्वित्या रुद्रामसवसंविन्धदाम्बणब्रह्माणोऽवसनेतु यज्ञैः घृदय नत्वं धनुवाभ्यस्तु सत्यास्तु यजमानस्य कामः स्वाहा अग्नेऽवसनेधाय नमः भूस्वाहा अग्नेनुमा भूस्वाहा वायुदं नमः सुस्वाहा सूर्यादं नमः भूद्भुवस्व स्वाहा प्रजापतैर्दं नमः एतत् होमसात्पुण्यार्थं पूर्णाहुतिं होष्यामि द्वादशगृहीणाज्येन शुचं पूरयित्वा एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्टौ नव दश एकादश द्वादश लेचि निलबडन्नंदरू ॐ सप्तदेग्ने समिधः सप्तजित्वा सप्तऋषयः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्मा यजन्ति सप्तयोनिरापृणस्वा घृतेन स्वाहा अग्ने सप्तवद इदं नमः ॐ पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अधो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ मसोर्धाराञ्जुहोति मसोर्मेधाराधरिति वा एषा हूयते भृतस्य वा एन मेधाधारामस्मिन् लोके बिन्दुमानोपतिष्ठत आद्यञ्जुहोति तेजो वा आद्यम् तेजोऽसोऽर्धारा तेजसेवास्मै तेजो वृन्धेऽथो कामामेव सोऽर्धारा कामानेवावरुन्धेयं कामयेत प्राणानस्यान्नाद्यम्बी